देखो एक दिन देखो কথা পড়বা দেখো তো। କହିଲି ଯେ ହେଲେ ତ ଜଲ୍ଦି ରଖିଦେଲି। ସିନ୍ଦୁର ଧୋଇ ହେଇଯିବା, ସିନ୍ଦୁର ଧୋଇ। स्वाहा इदं गणपतये। ॐ गणानन्त्वा गणपतिगुं भवामहे, प्रियानन्त्वा प्रियपतिगुं भवामहे, धीनां पार्थिपतिगुं भवामहे। वसुममहाहमजानि गर्भधमां त्वमजासि गर्भधम्। स्वाहा इदं गणपतये। तं गणपतये। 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 स्वाहा इदं गणपतये। गं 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 गणपतये। स्वाहा इदं गणपतये। तद् भगवती दुर्गादिभ्यः पुष्पं गृहीत्वा प्रार्थयित्वा ॐ खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डिं शिरः शङ्खं सन्धदतिं करिस्त्रिनयनां सर्वाङ्गभूषाभृतां नीलास्मद्योतिमास्य पाददशकां सेवे महाकालिकां जामस्तस्त्वपिते हरौ कमलजौ हन्तुं मधुं कैटभान् अक्षस्रगपरशृङ्गदेषु कुलिसम्बद्धं धनुष्कुण्डिकां दण्डं सपतिमसिं च चर्मचर्जं घण्टां सुराभरणं शूलं पादसुदर्शने च दधतिं हस्ते प्रसन्नाननां सेवे शैलिमभर्तिनिहो महालक्ष्मीं सरजस्थिताम् घण्टासुरहलानि शङ्खमुसरे शक्रां धनुः सायकम् हस्तब्धि दधतिं घनन्तविलसत् छितां सुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगतामाधारभूतं वः पूर्वावत्र सरस्वतीमनुभजे शुम्भादिदत्यार्दिनीम्। ॐ विद्युद्धाम समप्रभां मृगपदे स्कन्दस्थितां भीषणां कन्याभिः करवालखेटविलसत् भस्ताभिरासेवितां हस्ते चक्रगदाशिखीटविशिखां शापं गुणं तर्जने। बिभ्राणं मललात्मिकां शशिधरा दुर्गा त्रिनेत्रां भजे। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे नमो मां महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिकाय जय दुर्गाय नमो नमः। अद्यः चण्डिजज्ञेषु ध्यानपुष्पं समर्पयामि तमजासि गर्भदं मा। स्वाहा इदं गणपतये। ॐ गणानन्ता गणपतिगुं भवामहे प्रियानन्ता प्रियपतिगुं भवामहे धीनां पार्थिपतिगुं भवामहे वसुममहाहमजानि गर्भधमां तमजासि गर्भदं मा। स्वाहा इदं गणपतये। गं गणपतये। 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 स्वाहा इदं गणपतये। तत्र भगवती दुर्गादेव्यः पुष्पं गृहीत्वा प्रार्थयित्वा ॐ खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डिं शिरः शङ्खं सन्धरतिं करस्त्रिनयनां सर्वाङ्गभूषाभृतां नीलास्मद्योतिमास्य पाददशकां सेवे महाकालिकां जामस्तस्त्वपिते हरौ कमलजौ हन्तुं मधुं कैटभान् अक्षस्रगपरशृङ्गदेषु कुलिसम्बद्धं धनुष्कुण्डिकां दण्डं सपतिमसिं च चर्मचर्जं घण्टां सुराभरणं शूलं पादसुदर्शने च दधतिं हस्ते प्रसन्नाननां सेवे शैलिमभर्तिनिहो महालक्ष्मीं सरजस्थिताम् घण्टासुरहलानि शङ्खमुसरे शक्रां धनुः सायकं हस्तब्धि दधतिं घनन्तविलसत् छितां सुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगतामाधारभूतं वः पूर्वावत्र सरस्वतीमनुभजे शुम्भादिदत्यार्दिनीम् ॐ विद्युद्धाम समप्रभां मृगपदे स्कन्दस्थितां भीषणां कन्याभिः करवालखेटविलसत् भस्ताभिरासेवितां हस्ते चक्रगदाशिखीटविशिखां शापं गुणं तर्जने। बिभ्राणं मललात्मिकां शशिधरा दुर्गा त्रिनेत्रां भजे। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे नमो मां महाकाली महालक्ष्मी महासरस्वती त्रिगुणात्मिकाय जय दुर्गाय नमो नमः। अद्यः चण्डिजज्ञेषु ध्यानपुष्पं समर्पयामि। चण्डी माता की जय। जय। स्वाहा इदं चण्डिकाय। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। स्वाहा इदं चण्डिकाय। ऐं ह्रीं क्लीं चामुण्डाय विच्चे। स्वाहा इदं चण्डिकाय। ऐं ह्रीं क्लीं चामुण्डाय विच्चे। स्वाहा इदं चण्डिकाय। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। स्वाहा इदं चण्डिकाय।